श्रीकुलदेवता स्तुतिः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं। सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं। ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं। धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं। पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं। यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद् भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं। सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं। ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं। धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं। पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं। यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद् भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं। सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं। ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं
सङ्कटार्णवतारं तं नमामि कुलपालकं धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद् भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद् भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां
पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं। सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकम्। ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकम्। धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरम्। पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतम्। यः स्मरेत् श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं। सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकम्। ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकम्। धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरम्। पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतम्। यः स्मरेत् श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं। सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्।
आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते कुलदेवस्तुतिं पुण्यां पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम् आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते कुलदेवस्तुतिं पुण्यां पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम् आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं
मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं। ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं। धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं। पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं। ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं। धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं। पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं
भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम् आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते कुलदेवस्तुतिं पुण्यां पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम् आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते कुलदेवस्तुतिं पुण्यां पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम् आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं
धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद् भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं। ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं। धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद् भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं। ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं। धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेद् भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो
भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकम् पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं। सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकम्। ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकम्। धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरम्। पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतम्। यः स्मरेत् श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेत् भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं। सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकम्। ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकम्। धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरम्। पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतम्। यः स्मरेत् श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते। कुलदेवस्तुतिं पुण्यां पठेत् भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः। इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः। कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं। सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम्। आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं
यः करोति सदा भक्त्या तं वन्दे कुलनायकम् ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते कुलदेवस्तुतिं पुण्यां पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः कुलनाथं महावीर्यं भक्तरक्षापरायणं वंशपालं शुभं देवं वन्दे कुलपतिं प्रभुं सर्वदोषहरं शान्तं धर्ममार्गप्रवर्तकं गृहक्षेमप्रदातारं नमामि कुलदैवतम् आयुः श्रीबलसम्पत्तिं पुत्रपौत्रविवर्धनं यः करोति सदा भक्त्या तं वन्दे कुलनायकं ग्रहबाधाभयचेत्तारं शत्रुनाशकरं विभुं सङ्कटार्णवतारं तं नमामि कुलपालकं धनधान्यप्रदातारं सौख्यसमृद्धिवर्धनं भक्ताभीष्टप्रदं नित्यं वन्दे कुलसुरेश्वरं पितृप्रीतिकरं देवं कुलधर्मस्य रक्षकं मङ्गलप्रदमाद्यं तं नमामि कुलदैवतं यः स्मरे श्रद्धया नित्यं कुलदेवं दयानिधिं तस्य गृहे स्थिरा लक्ष्मीः शान्तिः सिद्धिश्च जायते कुलदेवस्तुतिं पुण्यां पठेद्भक्त्या समाहितः सर्वक्लेशविनिर्मुक्तो भवेत् सौभाग्यवान् नरः इदं स्तोत्रं शुभं दिव्यं कुलदेवप्रसादकं पठनात् सर्वसिद्धिः स्यात् कुलरक्षा न संशयः श्रीकुलदेवतास्तुतिः।